अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतस्तडितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। अशेषचिदचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाध्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः। फैन कुछ ಕೊರ್ಚುರೋ श्रीमद्वेदार्थ संग्रहे क्रमप्राप्तः नारायणस्य ब्रह्म शिव अंतर्यामित्वे प्रमाणम्। तस्य परमपुरुषस्य परात्परस्य श्रीमन्नारायणस्य परस्तादेव ब्रह्म शिव इन्द्रादयः सृष्टाः इति तु श्रुतम्। यथा समस्तभूतेषु अंतर्यामित्वं परमपुरुषस्य तथा ब्रह्मशिवयोः अपि अंतर्यामित्वं परमपुरुषस्य इत्येतस्मिन् विषये किं प्रमाणम् इति कदाचित् शङ्का समुपजायेत। अतः प्रमाणपुरस्सरमिदमर्थतत्त्वम् उपपादयति। इतिहासपुराणाभ्यां वेदं समुपबृंहयेदित्युक्तरीत्या वेदोक्तस्य अर्थस्य उपबृंहणरूपेण इतिहासपुराणादिवचनानि अस्मत्कृते पूर्णरूपेण सहयोगं कुर्वन्ति। तदाधारेणैव वेदार्थविशदीकरणमपि कर्तव्यम्। अतएव श्रुतीतिहासपुराणादीनां वेद उपबृंहणत्वेन रूपेण ब्रह्मयति इति ब्रह्म यद्ब्रह्मतत्त्वं वर्तते तस्य परं ब्रह्मतत्त्वस्य ब्रह्मणं करोति, नाम ख्यापयति, अवगमयति, बोधयति। उपसमीपे स्थित्वा वेदस्य समीपे एव भूत्वा उक्तस्य अर्थस्य ब्रह्मणं करोति, विशदीकरणं करोति, स्पष्टं करोति, सम्यक् बोधयति इत्यर्थः। अतः वेदोपबृंहणरूपेण इतिहासपुराणादिवचनानां ग्रहणम्। तदाधारेण एव ब्रह्मशिवयोः अपि अन्तर्यामित्वं तस्य परमपुरुषस्य इत्याकारकम् अर्थतत्त्वं प्रमाणपुरस्सरम् उपपाद्य पूर्वोक्तस्य अर्थस्य समर्थनं करोति। तद्ग्रन्थभागस्य आदौ पारायणं। महाभारते च ब्रह्मरुद्रसंवादे ब्रह्मा रुद्रं प्रत्याह तवान्तरात्मा मम च ये चान्ये देहि समुज्ञिताः इति रुद्रस्य ब्रह्मणश्च अन्येषां च देहिनां परमेश्वरो नारायणः अंतरात्मतया अवस्थित इति। तथा तत्रैव
विष्णुरात्मा भगवतो भवस्यामि ततेजसः तस्माद्धनुर्ज्या संस्पर्शं स विषेः महेश्वरः इति। तत्रैव एतौ द्वौ विबुधश्रेष्ठौ प्रसादक्रोधजौ स्मृतौ तदादर्शितपन्थानौ सृष्टिसंहारकारकौ इति। अंतरात्मतया अवस्थितनारायणदर्शितपथौ ब्रह्मसूत्रौ सृष्टिसंहारकार्यकरौ इत्यर्थः। महाभारतोक्तं स्फुटं वचनम् उपादाय प्रमाणं दर्शयति। महाभारते साक्षात् ब्रह्मरुद्र संवादः एव। तत्र चतुर्मुख ब्रह्मा रुद्रम् उद्दिश्य वक्ति, हे रुद्र, तवान्तरात्मा मम च, तव मम च अंतरात्मा न केवलम् आवयोः, ये च अन्ये देहिनः वर्तन्ते लोके तेषां सर्वेषां च अंतरात्मा सः नारायणः इति स्पष्टयति। ये च अन्ये देहि संज्ञिताः, देहि संज्ञया बोद्धुम् अर्हाः तेषां सर्वेषामपि अहमपि देहि, भवानपि देहि, एवमन्ये च इमे सर्वेपि देहिनः पांचभौतिकं देहञ्च उपादाय अत्र स्व कर्मभोगं कुर्वन्तः वर्तन्ते। तेषां सर्वेषां मम तव च अंतरात्मा सः नारायणः इति स्पष्टयति। अन्येषां तु कदाचित् नारायणः अन्तर्यामी भवेत्, परन्तु आवयोः कः इति कदाचित् संशयः जागरितः भवेत्। अतः रुद्रं प्रत्येव उपपादयति, मम तव च इति। अतः स्फुटरूपेण ब्रह्मणा चतुर्मुखेणैव उपपादितत्वात् परमशिवेन तदंगीकारात् स्वीकारात् महाभारते च इदं वचनमायाति इति कृत्वा परमपुरुषेण यदुक्तं श्रुतौ अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इत्यादिना प्रत्येकस्य भूतजातस्य अंतः अहम् अनेन जीवेन सह प्रविश्य तस्य भूतस्य नामव्याकरणं रूपव्याकरणं च करवाणी इत्यकथयत् खलु। तत् आवयोः अपि रूपव्याकरणं नामव्याकरणं तस्य परमपुरुषस्य प्रवेशादेव अभवत्। अहं चतुर्मुख ब्रह्मा तदनन्तरात्मत्वं प्राप्यैव अभवम्। त्वमपि सदाशिवः तस्य परमपुरुषस्य अंतरात्मत्वम् उपादाय एव अभवत्। अन्यथा महारुद्रत्वमपि तत्त्वत्कृते न सिद्ध्यति। चतुर्मुख ब्रह्म पदवाच्यत्वं तत्स्वरूपत्वमपि मत्कृते न सेत्स्यति इति तमर्थं स्पष्टयति श्रीमन्महाभारते। ब्रह्मणः एवमन्येषां च देहिनां परमेश्वरो नारायणः, परम ईश्वरः, श्रेष्ठः ईश्वरः, उत्तमोत्तमः, अग्रगण्यः ईश्वरः नारायणः सः अंतरात्मतया अवस्थितः। तथा तत्रैव नाम महाभारते एव
विष्णुरात्मा भगवतो भवस्यामित तेजसः भवस्य शिवस्य अमित तेजसः यस्य तेजसि मितिः नास्ति अमितं तेजः अप्रतिमं तेजः सदाशिवस्य रुद्रस्य परमपुरुषस्य उपासनबलेन तत्तादृशं तेजः तत् अप्रतिमं तेजः तादृश तेजो राशि विशिष्टः सः रुद्रः कदाचित् एषः रुद्रः एव किं परमेश्वरः नारायणः इति भ्रमोत्पत्तिरपि भवति तत्तादृशरीत्या तदीयम् ऐश्वर्यं तदीयं तेजः तदीयं वीर्यं तदीयं सामर्थ्यं निखिलमपि तादृशम् अप्रतिमं तदीयं तेजः अतः अमित तेजसः तस्य शिवस्य कस्य भवस्य यद् भगवतः भवस्य आत्मा विष्णुः तदीयम् ऐश्वर्यमालोक्य भगवान् सदाशिवः इत्येव वक्तुं शक्यते तत्तादृश तेजो राशि विशिष्टः सः सदाशिवः अत्रापि लोके गुरूणाम् अपरिमित तेजस्त्वमालोक्य सामर्थ्यमालोक्य तेजो राशिमालोक्य पूज्य भावेन भगवच्छब्द प्रयोगः अपि क्रियते भगवान् रामानुजाचार्यः भगवान् शंकराचार्यः भगवान् बादरायणः इत्यादि रूपेण बहुत्र भगवच्छब्द प्रयोगः क्रियते यद्यपि भगवच्छब्द प्रयोगः साक्षात् परमपुरुषे एव मुख्यवृत्तः परन्तु भगवद्गुण अंशस्य एतेष्वपि संभवात् तत्तादृश ऐश्वर्य वैशिष्ट्यम् एतेष्वपि संभवति इति कृत्वा तेषु पूज्यार्थे भगवत्सदृश पूज्यता एतेष्वपि समागच्छति इति धिया भगवच्छब्द प्रयोगं कृत्वैव उपपादनं कुर्वन्ति साक्षात् परमपुरुषः एव स तु भगवान् एव परन्तु भगवदुपासन बलेन सदाशिवोऽपि भगवच्छब्दवाच्यो भवति चतुर्मुख ब्रह्मापि भगवच्छब्दवाच्यो भवति तदुपासन बलेन तदीयम् अमितं तेजः आलोक्य साक्षात् वयमेव भगवच्छब्द प्रयोगं कुर्मः एवं तत्तादृशस्य अमित तेजसः भगवतः भवस्य रुद्रस्य आत्मा कः इति चेत् विष्णुः आत्मा विष्णुः विष्णुरात्मा भगवतो भवस्यामित तेजसः तस्माद् धनुर्ज्या संस्पर्शं न विषेहे महेश्वरः तस्मात् कारणात् धनुर्ज्या संस्पर्शं धनुः तस्य ज्या तन्तुः तस्य स्पर्शमपि महेश्वरः न विषेहे नाम कोऽपि तदीयं तादृशं स्वरूपं न ज्ञातुं शक्नोति एवम् उक्त्वा तत्र मुख्यं वचनं तु भवस्य अमिततेजसः अंतरात्मा विष्णुः स्पष्टं वाक्यम् अंतरात्मत्वं तस्मिन् समागतम् उपपादितं च
तत्रैव पुनः एतौ द्वौ विबुधश्रेष्ठौ पंडितश्रेष्ठौ इत्यर्थः। कौ द्वौ चतुर्मुखमहेश्वरौ, एकः प्रसादजः अपरः क्रोधजः। परमपुरुषस्य प्रसादात् प्रसन्नतातः समुत्पन्नः, अपरः क्रोधात् समुत्पन्नः सदाशिवः। अतः क्रोधजः एषः प्रसादजः। प्रसादगुणविशेषः वर्तते चेदेव सृष्टिर्भवितुमर्हति। ये परं पूर्णरूपेण त्रस्ताः ते केनापि कार्येण कमपि उत्पादयितुं नार्हन्ति। प्रसादः अपेक्षितः। अतः चतुर्मुखः सृष्टिकार्यं कर्तुं शक्नोति, यतो हि परमपुरुषस्य प्रसादगुणात् सः समुत्पन्नः। परमपुरुषस्य क्रोधगुणात् समुत्पन्नः सः सदाशिवः। अतः क्रोधजमूर्तिः सः लयं कर्तुं शक्नोति। विनाशार्थं लयार्थं क्रोधः अपेक्षितः। अस्माकं सहस्र अपराधादिकं सोढुम् अशक्नुवानः सः सदाशिवः क्रोधेन अस्मान् लयं करोति, अस्मदीय कर्मगतिं परिपूरयति। क्रोधो नास्ति चेत् तन्न भवितुमर्हति। अतः परमपुरुषस्य प्रसादक्रोधजौ इमौ द्वौ इति तत्सृष्टौ, तस्मात् सृष्टौ इमौ द्वौ अपि। न केवलं तावदेव, तेन आसमन्तात् दर्शितपन्थानौ इमौ। संपूर्णरूपेण सः परमपुरुषः यं मार्गदर्शनं करोति तद्दर्शितमार्गेणैव इमौ द्वावपि चलतः कार्यं कुरुतः, स्वीयं दायित्वं निर्वहतः। अतः तदादर्शितपन्थानौ एकस्य कृते सृष्टिकार्यस्य मार्गदर्शनमकरोत्, अपरस्य कृते लयकार्यस्य मार्गदर्शनमकरोत्, करोति च। अतः द्वावपि क्रमेण सृष्टिसंहारकौ इमौ द्वावपि तदादर्शितपन्थानौ। अतः सः मार्गदर्शनमपि कथं करोति? प्रत्येकस्य सृष्टौ अपि एषः मार्गदर्शनं कुर्यात्, प्रत्येकस्य लयेपि सदाशिवस्य कृते सः नारायणः मार्गदर्शनं कुर्यात्। कथं करोति? अन्तरात्मतया एव अवस्थाय सः करोति। साक्षिरूपेण भूत्वा स्वयं मार्गदर्शनं करोति। अतः तन्मार्गदर्शनानुगुणं ये ते चलन्ति, यथा वयमपि तदादर्शितपन्थानः तदन्तर्यामिकाः एव तन्मार्गदर्शनेनैव चलामः, प्रवृत्ता भवामः, जीवनस्य निर्वहणं कुर्मः। तथा इमौ द्वावपि तदादर्शितपन्थानौ एव सृष्टिसंहारकारकौ। अंतरात्मतया अवस्थितः कः? नारायणः। तदादर्शितपथौ तस्य नारायणस्य समन्ताद्दर्शितपथौ संपूर्णरूपेण किञ्चिदिव मार्गदर्शनं कृत्वा सः अपगच्छति, स्वतन्त्ररूपेण करोति इत्यपि न। पूर्णरूपेण प्रत्येकस्मिन्नपि कार्ये सृष्टौ सहैव अवस्थाय मार्गदर्शनं कुरुतः। द्वावपि इमौ। अतः सृष्टिसंहारकार्यकरौ इमौ। तदादर्शितपथौ एव कार्यकरौ। तस्य मार्गदर्शनं न भवति चेत् इमौ
तदुभयमपि कार्यं कर्तुं न शक्नुतः। अतः सृष्टिसंहारकार्यकरौ इमौ द्वौ ब्रह्मरुद्रौ इत्येवं रूपेण स्फुटम् उपपादयति खलु अत्र। अतः परमपुरुषान्तर्यामिकौ इमौ द्वावपि इति तु स्पष्टम् अवगतं भवति। तदग्रे केचन तु ईश्वरस्य निमित्तकारणत्वमात्रम् अङ्गीकुर्वन्ति, यथा नैयायिकाः। वेदान्तिनां मध्येपि शैवाः परमपुरुषस्य केवलं निमित्तकारणत्वम् अङ्गीकुर्वन्ति, नैयायिकवत् केवलनिमित्तकारणत्वं न कथमपि श्रुतिसम्मतम्, अपि तु अभिन्ननिमित्तोपादानकारणत्वमेव श्रुतिसम्मतम्, तदेव श्रुतिः उपपादयति। अतः शैवोक्तं निमित्तकारणत्वं सर्वथा श्रुत्यनुगुणं कारणत्वं न इति तत् परित्यजति, तत् खण्डनं करोति। तत् कथमिति अग्रिमग्रन्थभागे दर्शयति। निमित्तोपादानयोस्तु भेदं वदन्तो वेदबाह्या एव स्युः, जन्माद्यस्य यतः प्रकृतिश्च प्रतिज्ञा दृष्टान्तानुपरोधात् इत्यादि वेदवित्प्रणीतसूत्रविरोधात्। सदेव सौम्येदमग्रासीदेकमेवाद्वितीयं ब्रह्मवनं ब्रह्मसवृक्ष आसीद्यतोऽद्यावा पृथिवी निष्ठचक्षुः ब्रह्माध्यतिष्ठद्भुवनानि धारयन् सर्वे निमेषा जज्ञिरे विद्युतः पुरुषादधि न तस्य शेकश्च न तस्य नाम महद्यशः नेह नानास्ति किंचन सर्वस्य वशी सर्वस्येशानः पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः नान्यः पन्था अयनाय विद्यते इत्यादि सर्वश्रुतिगणविरोधाच्च। निमित्तम् उपादानम् इति अनयोः द्वयोः ये भेदं वदन्ति ते वेदमङ्गीकुर्वन्ति चेदपि वेदबाह्याः एव। वेदस्य प्रामाण्यमङ्गीकुर्वन्ति, युक्त्यनुगुणं वाक्यं प्रमाणम् इत्येवं रूपेण युक्त्यनुग्राहक तर्कानुग्राहक श्रुतिः प्रमाणम्। तर्कविरोधो भवति चेत् तत्र श्रुतेः प्रामाण्यं नाङ्गीक्रियते इति युक्त्यैकप्रामाण्यवादिनः। एवं परमपुरुषस्य केवलं निमित्तकारणत्वम् अङ्गीकुर्वन्ति तेपि वेदबाह्याः एव। कुतः वेदबाह्याः इत्युच्यते इति चेत् वेदे अनयोः द्वयोः अपि निमित्तोपादानयोः अनयोः वेदे तु इदं द्वयमपि निमित्तकारणत्वम् उपादानकारणत्वम् इति इदम् उभयमपि परमपुरुषस्यैव इति उपवर्णयति। अतः तद्विरोधप्रतिपादनात्
तत् न्याय्यन्न भवति सर्वथा तिरस्कारार्हं भवति स्वीकारार्हन्न भवति अतः स्पष्टयति ये परन्निमित्ता उपादानयोः भेदं वदन्ति ते वेदबाह्याः एव कुतः वेदानुगुणसूत्रविरोधात् वेदानुगुणं सूत्रं जन्माद्यस्य यतः इति जन्म सृष्टि स्थिति लयः यतः तत् परं ब्रह्म यस्मात् कारणात् सृष्टिरपि भवति स्थितिरपि भवति लयोऽपि भवति सृष्टि स्थिति लयादिकं निखिलमपि परमपुरुषस्य परस्तात् भवति तदुपपादनं पुनः प्रकृतिश्च प्रतिज्ञा दृष्टान्तानुपरोधात् इत्यादि वेदवित् प्रणीत सूत्रं यद्वर्तते तस्यापि विरोधो भवति वेदे सदेव सौम्येदमग्रासीदेकमेवाद्वितीयं सदेव इदम् एकम् अग्रे आसीत् इत्युपपादयति तदेव बहु अभवत् इत्युपपादयति ब्रह्मवनं ब्रह्म स वृक्षः इत्यपि वदति कार्यरूपेण वृक्षाणां समूहः वनं वृक्षसमूहरूपवनमपि ब्रह्मैव वृक्षमपि ब्रह्मैव वृक्षोऽपि ब्रह्मैव चेत् कारणमपि ब्रह्मैव कार्यमपि ब्रह्मैव तन्तुरपि ब्रह्मैव तन्तुना समुत्पन्नः पटोऽपि ब्रह्मैव कुतः यतः द्यावा पृथिवी निष्ठचक्षुः यस्मात् कारणात् इदं द्योपृथिव्यादिकं निखिलमपि बहिरागत्य कार्यार्थम् उपस्थिताः अभवन् ब्रह्मैव भुवनानि धारयन् अध्यतिष्ठत् अधिष्ठानं नाम तदन्तः बहिश्च सर्वतः उपस्थाय तस्य आधाररूपेण तत् परमपुरुषतत्त्वं भवति तस्मादेव निखिलं जगत् यत्किमपि कलाकाष्ठादिरूपेण निमेष घण्टादिरूपेण कालः वर्तते स च कालोऽपि तस्मादेव समुत्पन्नः सर्वे निमेषा जज्ञुरे कस्मात् एतस्मात् विद्युतः पुरुषात् अधि योऽयं विद्युत् इत्येवं रूपेण वर्तते प्रकाशभूयिष्ठं तस्यापि आधाररूपेण तस्मादधिकरूपेण तत्तादृशप्रकाशादपि अधिकप्रकाशरूपेण विद्यमानः सः परमपुरुषः तस्मादेव इदं निखिलमपि कालादिकं निमेषादिकं दिगादिकम् आकाशादिकं निखिलमपि समुत्पन्नम् यदि परमपुरुषस्य तस्य केवलं निमित्तकारणत्वं तर्हि इदं निखिलमपि परमपुरुषात् उत्पन्नं परमपुरुषस्वरूपम् इति तु उपपादयितुमेव न शक्यते मृद्घटरूपेण भवति चेदेव मृदयं घटः इति वक्तुं शक्यते विश्वं परमपुरुषात् समुत्पन्नं भवति चेदेव इदं निखिलं जगत् परमपुरुषस्वरूपं विश्वरूपः सः परमपुरुषः इत्येवं रूपेण उपपादयितुं शक्यते स एव विश्वरूपेण भवति चेदेव खलु विश्वरूपः परमपुरुषः
मृदेव घटरूपेण भवति चेदेव खलु मृदयं घटः अन्यथा श्रुत्युक्तम् एतदर्थतत्त्वादिकं निखिलमपि विरोधाय कल्पते यदि जगदिदं वर्तते तत्कृते प्रकृतिरेव उपादानकारणं निमित्तकारणमेकमेव परं ब्रह्म यथा कुलालादयः घटादिकं प्रति इत्युपपाद्यते तदानीं वेदविरोधः भवत्येव वेदानुगुणसूत्रविरोधः अपि भवति न केवलं तावदेव साक्षात् प्रोक्तानां श्रुतीनामपि विरोधः सम्भवति न तस्येषेकश्च न तस्य नाम महद्यशः तस्य महद्यशः परमपुरुषस्य ईशः अपरः कश्चन नास्ति यदि निमित्तकारणं तस्य निमित्तकारणमपि कस्माच्चित् उत्पन्नम् अतः तस्यापि कारणम् अन्यः कश्चिदस्ति इत्येवं रूपेण भवति तदेव निमित्तकारणं तदेव उपादानकारणं तर्हि तत्कृतेपि उपादानं किमपि अस्ति चेत् तत् स्वयमेव तत्कृते अपरं किमपि उपादानं कारणं न भवितुमर्हति तदानीमेव इदं श्रुतिवाक्यं स्फुटम् अवगतं भवति यदि उपादानकारणं निमित्तकारणम् अन्यं तर्हि नाना न अस्ति इत्यस्य कथं अन्वयः एकमेव कारणं नाना कारणं न इति तु उपपादयितुमेव न शक्यते सर्वस्य अयम् एक एव वशी यदि उपादानकारणमपि वशी निमित्तकारणमपि वशी तदानीम् एक एव वशी इति कथं वक्तुं शक्यते एक एव ईशानः इति वक्तुं कथं शक्यते श्रुतौ तु एकस्यैव ईशानत्वम् उपपादितम् एकस्यैव वशित्वमपि उपपादितम् एकस्यैव अधिष्ठातृत्वमपि उपपादितम् एकस्यैव तस्य परमकारणत्वम् उपपादितम् यदि कारणद्वयं तर्हि परमकारणत्वोपपादनं तस्य परमपुरुषस्य न सम्भवत्येव अतः निमित्तकारणमपि तदेव उपादानकारणमपि तदेव एकमेव तस्मिन्नेव वर्तते अतः परमकारणं तत् परं ब्रह्म इत्युपपादयितुं शक्यते पुरुष एवेदं सर्वम् इत्युपपादनमपि तदानीमेव सम्भवति यदि सः स्वयं प्रपञ्चरूपेण अभवत् पुरुषरूपेण अभवत् भूतजातरूपेण अभवत् विश्वरूपेण अभवत् यद्भूतं यच्च भव्यं सर्वमपि परमपुरुषः एव एतादृशं परमपुरुषस्य स्वरूपमेव इदं निखिलं जगत् इत्येव अस्माभिः अवगन्तव्यम् तस्यैव एककारणत्वम् अस्माभिः निर्धार्य उपपादनीयम् अङ्गीकार्यम् तत्तादृशस्य तस्य एकस्य उपासनेन विना आराधनेन विना ध्यानेन विना अनुसन्धानेन विना अन्यः मार्गः नास्ति नान्यः पन्थाः अयनाय प्राप्त्यै मोक्षाय विद्यते इत्यादि सर्वश्रुतिविरोधभयभीत्यापि इदमेव अस्माभिः अङ्गीकर्तव्यम् इति उपपाद्य उपसंहारं करोति तदग्रे अग्रिमं विषयं अग्रिमे वर्गे आलोकयामः श्रीमते रामानुजाय नमः दासन पारायणं पण्णिक्को நான் இப்போ வெளியில போனதுக்காக